वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् अदसीपुष्पसङ्काशं हारनूपुरशोभितं रत्नकङ्गनकेयूरं कृष्णं वन्दे जगद्गुरुम् कुटिलालकसंयुक्तं पूर्णचन्द्रनिवारणं विलसत्कुण्डलधरं कृष्णं वन्दे जगद्गुरुम् मन्दारगन्धसंयुक्तं चारुहासं चतुर्भुजं वर्गीपिञ्जावसूडाङ्गं कृष्णं वन्दे जगद्गुरुम् उद्बुल्लपद्मपत्राक्षं नीलजोतसन्निभं यादवानां शिरोरत्नं कृष्णं वन्दे जगद्गुरुम् रुक्मदिक्केलिसंयुक्तं पीताम्बरसुशोभितं अवादतुलसीगन्धं कृष्णं वन्दे जगद्गुरुम् गोपिकानां कुशत्वङ्गकुङ्कुमादितवत्सलं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुम् श्रीवत्साङ्गं मघोरस्कं मनमालाविराजितं चन्द्रचक्रधरं देवं कृष्णं वन्दे जगद्गुरुम् कृष्णाष्टकम् इदं पुण्यं राजरुद्राय यत्परे कोटिजन्मकृतं पावं सत्यमेव विनयस्यति कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः।